श्रीनवग्रह पीडाहरस्तोत्रम् सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेन पिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामी करच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतु धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्ताश्चग्रजनमाग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेन पिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामी करच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतु धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्ताश्चग्रजनमाग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः
सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामी करच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतु धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्ताश्च ग्रजनमाग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामी करच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतु धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्ताश्च ग्रजनमाग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः
करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतो जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेन पिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्ताश्चग्रजनमाग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतो जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेन पिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्ताश्चग्रजनमाग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतो जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो
पद्मरागनिभानेना देहेना पिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानेकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्ताश्चग्रजनमाग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाले भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतो जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेना देहेना पिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानेकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्ताश्चग्रजनमाग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाले भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतो जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेना देहेना पिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानेकमनसः
ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामी करच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्ताश्चग्रजनमाग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतो जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेन पिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामी करच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्ताश्चग्रजनमाग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतो जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेन पिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो
धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्ताश्च ग्रजनमाग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाले भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतो जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेनापिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्ताश्च ग्रजनमाग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाले भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतो जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेनापिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः
ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्ताश्चग्रजनमाग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतो जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेना पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्ताश्चग्रजनमाग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतो जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेना पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो
भिन्नाञ्जन च यच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्ताश्चग्रजनमाग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतो जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेनापिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुम्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामी करच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिन्नाञ्जन च यच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्ताश्चग्रजनमाग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतो जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेनापिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुम्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामी करच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिन्नाञ्जन च यच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः
शिवपूजा परो राहुग्रहपीडाव्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनेश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरिण्यो वरदः शुभः शिवभक्ताश्चग्रजनमाग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतो जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामी करच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनेश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरिण्यो वरदः शुभः शिवभक्ताश्चग्रजनमाग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतो जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामी करच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनेश्च विभीषणः
पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्ताश्चग्रजनमाग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतो जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेन पिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्ताश्चग्रजनमाग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतो जगदाप्यायनकरो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतो पद्मरागनिभानेन देहेन पिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेहेन चारुद्युतकरतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतो धातु चामीकरच्छायः सर्वज्ञानकृतालयः बृहस्पतिः सदा कालमीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतो भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतो नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहुग्रहपीडा व्यपोहतो धूम्राकारो ग्रहः केतुरेशान्यां दिशि स्थितः वर्तुलोतीव विस्तीर्णलोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः
शिवभक्ताश्चग्रजनमाग्रहपीडां व्यपोहतो एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः।